वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते परमलघुमंजुषा नामके ग्रंथे कारक निरूपणाख्ये पाठे अयं तृतीयः पाठः भवति। तदधिकृत्य कारक विषयकं किञ्चित् अत्र अध्यापयिष्यते भवतां कृते। अत्र मुख्यांशाः ये वर्तन्ते ते इत्थं सन्ति। संप्रदान निरूपणं, तत्र संप्रदान विषये वृत्तिकारमतं, चतुर्थ्यर्थ निर्णयः, संप्रदानस्य लक्षणान्तरम्, अपादान स्वरूपं, तत्र अपादान विषये भूषणकार मतानुवादः तत्खण्डनम्, अधिकरण विचारः, अधिकरण त्रैविध्यं, षष्ठी विचारश्च इत्येतान् अंशान् अधिकृत्य अध्यापयिष्यामि। भवद्भिः अस्मात् पाठात् प्राक् कारक निरूपणाख्ये द्वितीये पाठे ये विषयाः अधीताः तेषाम् एकवारम् अतीव संक्षेपेण प्रस्तावः क्रियते। तथा हि प्राचीनोक्त कारक लक्षणं तन्निराकरणं, तार्किकोक्त कर्तृत्व लक्षणं तद्दूषणं, कर्मत्व विचारः, तार्किक मते कर्मत्वं तत्खण्डनं च, सकर्मकत्वाकर्मकत्व लक्षणं, करणत्व निरूपणम् इत्यादयः अंशाः पूर्वस्मिन् पाठे अधीताः। अनेन इदं स्पष्टं यत् भवद्भिः कर्मकारक विषये करणकारक विषये च ज्ञानं प्राप्तम्। सम्प्रति पाठेऽस्मिन् संप्रदान विषयम् अधिकृत्य तत्र वृत्तिकारमतं, चतुर्थ्यर्थः, उद्देश्यः, तत्र मीमांसाशास्त्र प्रमाण प्रदर्शनं, संप्रदानम् इत्यत्र दाधात्वर्थः उपलक्षणम्, अपादानत्व निरूपणं, तत्र भूषणकारमतखण्डनं, ततः अधिकरण विचारः, तस्य त्रैविध्यम्, अन्ते च षष्ठी विषये कश्चन विचारः इत्येते विषयाः अत्र पाठे मुख्यत्वेन अध्याप्यन्ते। तत्र आदौ संप्रदान निरूपणं। किं नाम संप्रदानत्वम् इति विचारयामः। तत्र क्रियामात्र कर्म संबंधाय क्रियायाम् उद्देश्यं यत् कारकं तत्त्वं संप्रदानत्वम्। यथा ब्राह्मणाय गां ददाति इत्यत्र दान क्रिया कर्मीभूत गो संबंधाय ब्राह्मणः दान क्रियोद्देश्यः गोब्राह्मणयोः स्वस्वामी भाव संबंधः। धात्वर्थभूत कर्म संबंधार्थं क्रियायाम् उद्देश्यभूतम् अर्थात् यदुद्दिश्य कर्म क्रियते तत्कारकं संप्रदानं भवति। उद्देश्य कर्मणोः परस्परं स्वस्वामी भाव ज्ञेय ज्ञातृभावादि संबंधः। ज्ञेय ज्ञातृभाव संबंध उदाहरणं तु चैत्रो मैत्राय कथां श्रावयति इत्यादि। तत्सर्वम् अग्रे विचारयिष्यते विस्तरेण। एवम् अनया रीत्या संप्रदान लक्षणमुक्तं। क्रियामात्र कर्म संबंधाय क्रियायाम् उद्देश्यं यत् कारकं तत्त्वं संप्रदानत्वम् इति। एवम् उक्ते पुनः तत्र वृत्तिकाराणां कश्चन मतभेदः वर्तते सूत्रकारापेक्षया। अतः सः विचारः अधुना प्रवर्तते। तत्र संप्रदानं चतुर्थी विभक्तेः अर्थः इति सूत्राल् लब्धम्। तत्र न कस्यापि विप्रतिपत्तिः, किन्तु संप्रदान शब्दस्य अर्थनिरूपणे अस्ति भाष्यकृतां वृत्तिकाराणां च मतभेदः। तत्र वृत्तिकाराः मन्यन्ते यत् टी घूभादिवत् लघ्वीं संज्ञाम् अकृत्वा संप्रदानमिति महासंज्ञाकरण सामर्थ्यात् सम्यक् प्रदीयते अस्मै इति संप्रदानमिति अन्वर्थ संज्ञा अत्र विज्ञेया। तथा च अन्वर्थ संज्ञा बलात् दाधात्वर्थः मुख्यः व्यापारः वास्तविकः ग्राह्यः। यः स्वस्वत्व निवृत्ति पूर्वक परस्वत्व आपादन रूपः इत्येतादृशः दाधात्वर्थः मुख्यः व्यापारः अत्र ग्राह्यः। एवञ्च
तादृश व्यापारजन्य फलाश्रय कर्मणा संबंधुम अभिप्रेतस्यैव संप्रदानत्वं न तु अन्यस्य इति वृत्तिकाराणाम अभिप्रायः। एवंच विप्रायगाम ददाति इत्यादि स्थले भवति संप्रदानत्वं यतो हि तत्र स्वत्व निवृत्तिपूर्वक परस्वत्व आपादन रूप व्यापारजन्य फलाश्रयेण कर्मणा गवा संबंधुम अभिप्रेतस्य विप्रस्य संप्रदानत्वं सिद्ध्यति। किंतु रजकाय वस्त्रं ददाति इति प्रयोगः तन्मते असाधुर्भवति। यतो हि तत्र दानरूपे दाधात्वर्थे व्यापारे सत्यपि दाधातोः मुख्योऽर्थः तत्र नास्ति। रजकाय स्वस्वत्व निवृत्तिपूर्वकतया प्रदानं नास्ति तत्र इति कृत्वा अतः तत्र संप्रदानत्वमपि नास्ति। यतः संप्रदानत्वं नास्ति तर्हि तदुद्दिश्य चतुर्थी विभक्तिः प्रवर्तते सापि तत्र न भवति। यदि केनचित् क्रियते चेत् असाधुरेव इति कृत्वा रजकाय वस्त्रं ददाति इत्यपेक्षया रजकस्य वस्त्रं ददाति इत्येव प्रयोक्तव्यम् इति वृत्तिकाराणाम् अभिप्रायः। तत्र शेषषष्ठी वा ज्ञेया इति। भाष्यकृतस्तु अन्यथा मन्वते। तैः संप्रदानमिति संज्ञायाः अन्वर्थत्वं नाङ्गीकृतम्। अतः दाधात्वर्थ व्यापारजन्य फलाश्रयस्य कर्मणा संबंधुम अभिप्रेतस्यैव संप्रदानत्वम् इति नास्ति। किन्तु यत्किंचित् धातुपात्त व्यापारजन्य फलाश्रय रूप कर्मणा संबंधुम अभिप्रेयमाणः अर्थः संप्रदानम् इति सूत्रार्थाश्रयणमेव तैः कृतम्। तथा च रजकाय वस्त्रं ददाति इत्यत्र दाधातोः निर्णेजनानुकूल इच्छारूपः व्यापारः तत्र तादृश इच्छारूप व्यापारजन्य निर्णेजनानुरूप फलाश्रयत्वेन कर्मत्वात् कर्मणा वस्त्रेण अभिप्रेयमाणत्वात् रजकस्य संप्रदानत्वं युज्यते इति रजकाय वस्त्रं ददाति इति प्रयोगः साधुरेव। भाष्यकृतामेवम् अभिप्रायः अस्ति इत्यत्र भाष्यकृता कृतः शिष्याय चपेटां ददाति इति प्रयोगः एव तत्र प्रमाणम्। तत्र भाष्ये खण्डिकोपाध्यायः शिष्याय चपेटां ददाति इति प्रयोगः भाष्यकारेण कृतः। तेन किं ज्ञायते तत्रापि यदि परस्वत्व उत्पत्तिः स्वस्वत्व निवृत्ति इत्येतादृश व्यापारः वर्तते तादृश व्यापार फलाश्रयः यद्वर्तते तेन कर्मणा संबद्धुमिष्यमाणत्वं यत्किंचित् अस्ति चेत् तादृशस्य संप्रदानत्वं तत्र विधेयम् इति कृत्वा यदि एवम् अभिप्रायः स्यात् तर्हि तत्र भाष्यकृता शिष्याय चपेटां ददाति इत्यत्र चतुर्थी नैव प्रयुक्ता स्यात्। अतः भाष्यकार अभिमततया अत्र रजकाय वस्त्रं ददाति इत्येव मन्तव्यम्। एतच्च तदानीमेव संगच्छते यदा अन्वर्थ संज्ञा अत्र न स्वीक्रियते। तदेव उक्तम् अन्यथा तत्रापि प्रयोगे दाधातोः मुख्योऽर्थः स्वस्वत्व निवृत्तिपूर्वक परस्वत्व आपादन रूपः नास्ति। तत्र नाम शिष्याय चपेटां ददाति इत्यत्र तत्र ददातेः संयोग विशेषानुकूल व्यापारः अर्थः। तादृश व्यापारजन्य फलाश्रय कर्मणा चपेटया नाम संबंधुम अभिप्रेतस्य शिष्यस्य संप्रदानत्वम् आश्रित्य शिष्याय चपेटां ददाति इति प्रयोगः तैः कृतः। वृत्तिकारोक्तरीत्या तु अन्वर्थ संज्ञा बलात् दानार्थक धातु योगे एव यदि संप्रदान संज्ञा प्रवर्तेत तर्हि प्रकृते मुख्यार्थ संबंधाभावात् शिष्याय चपेटां ददाति इति भाष्यकृतः प्रयोगोऽपि असंगतः स्यात्। तस्मात् अनेन भाष्य प्रामाण्येन ज्ञायते यद् भाष्यकाराणां मते अस्याः संप्रदान संज्ञायाः अन्वर्थत्वं नास्ति इति। अतः रजकाय वस्त्रं ददाति इति स्थलेपि ददातेः निर्णेजनानुकूल व्यापारार्थकत्वमादाय तादृश व्यापारजन्य फलाश्रय कर्मणा वस्त्रेण संबंधुम् अभिप्रेतस्य रजकस्य संप्रदानत्वं वक्तुं शक्यते। अतः तन्मते रजकाय वस्त्रं ददाति इति प्रयोगः साधुरेव। अन्वर्थ संज्ञायाः अस्वीकाराच्चैव तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् इति सप्तशति श्लोकोऽपि संगच्छते इति मूले उक्तं। तदा चक्ष्व असुरेन्द्राय इति तत्र प्रयुक्तमस्ति।
तत्र कथमपि दाधात्वर्थः एव नास्ति तत्र तद् कथयति अन्यथा अत्रापि दाधात्वर्थत्वाभावात् असुरेन्द्राय इति संप्रदानत्वं तत्र न स्यादेव अतएव आरंभेऽपि ग्रंथकारेण चैत्रो मैत्राय वार्तां कथयति इत्यादि उदाहरणं दत्तं तत्रापि दाधातोरभावः अस्ति एव। एवञ्च एतादृशस्थलेष्वपि संप्रदानत्वं सिद्ध्यति। अत्र इदं ज्ञातव्यं संप्रदान संज्ञा विधायक सूत्रे कर्मणा यमभिप्रेति स संप्रदानम् इत्यत्र संपूर्वकः दाधातुः पठितः सम्यक् प्रदीयते अस्मै इति तदेव स्वीकृत्य वृत्तिकृद्भिः अन्वर्थसंज्ञात्वं स्वीकृतं। तथा चेत् यत्र दाधातु घटितः प्रयोगः तत्रैव संप्रदानसंज्ञा स्यात्। तथा सति तदा चक्ष्वासुरेन्द्राय स च युक्तं करोतु तत् मैत्राय वार्तां कथयति इत्यादि स्थलेषु दाधातोः अभावात् संप्रदानत्वं न सिद्ध्येत्। अत एव उक्तं लघुशब्देन्दुशेखरे नागेशेन यदा इदं सूत्रं व्याख्यातुं तत्र आरब्धं नाम दाधात्वर्थः उपलक्षणं क्रियामात्रस्य अतः दानक्रियाभावेपि उद्देश्यत्वं यत्र वर्तते तत्र संप्रदानसंज्ञा भवत्येव इति एतावता संप्रदानसंज्ञामाश्रित्य भाष्यकाराणां वृत्तिकाराणां च मतभेदः प्रस्तुतः। तत्र भाष्यकाराणामेव परम प्रामाण्यम् अस्माकं मते इति कृत्वा अन्वर्थसंज्ञात्वं तत्र न स्वीक्रियते। अधुना चतुर्थ्यर्थनिर्णयः क्रियते। चतुर्थ्यर्थः कः इति तत्र चतुर्थ्यर्थः कः इति जिज्ञासायां ग्रन्थकारः वदति संप्रदानचातुर्थ्यर्थः उद्देश्यः इति। तथा च ब्राह्मणोद्देश्यक गोकर्मक दानमिति बोधः भवति तस्मात्। एवमेव मेत्रोद्देश्यक वार्ताकर्मकं कथनम् इति च बोधः भवति। अयं सर्वोऽपि अर्थः सूत्रादेव लब्धः यत् कर्मणा यमभिप्रेति स संप्रदानम् इति। तस्य च अयमर्थः कर्मसंज्ञकेन गवादिद्रव्येन सम्बन्धुं कर्ता यमभिप्रेति ईप्सति उद्दिशति इति यावत् तत्र उद्देश्यत्वं तत्रापि वर्तते इति सूत्रादेव तत् ज्ञायते। तथा च यत्किंचित् धातुपस्थाप्य व्यापारजन्य फलाश्रयत्वरूप कर्म संबंधाय क्रियायां यदुद्देश्यं तत्संप्रदानम् इत्यर्थात् उद्देश्यस्य चतुर्थ्यत्वं फलति। एवञ्च पाणिनिसूत्रेणापि उद्देश्यः एव चतुर्थ्यर्थः इति लाभात् सिद्धमिदं चतुर्थर्थः उद्देश्यः भवति इति। तत्र उद्देश्यः चतुर्थर्थः इत्यत्र मीमांसा शास्त्रम् अपि प्रमाणमस्ति। तथा हि ग्रन्थान्तरेषु भूषणसार मंजूषादि ग्रन्थेषु अयं विचारः विस्तरेण विवेचितः अत्र संग्रह्य प्रस्तूयते प्रमाणाय। तथा हि उद्देश्यत्वं नाम प्राधान्यं तच्च चतुर्थी विभक्त्या प्रतीयते इति तस्मिन्नपि दर्शने स्वीकृतमस्ति। नाम मीमांसा दर्शने प्रासन्वन्मेत्रावरुणाय दण्डप्रदानम् इत्यधिकरणे क्रीते सोमे मेत्रावरुणाय दण्डं प्रयच्छतीति विहितं दण्डदानं न प्रतिपत्तिः किन्तु चतुर्थी श्रुत्या अर्थकर्म इति तत्र निर्णयः। तेन च प्रकरणेन चतुर्थी विभक्तेः उद्देश्यत्वं तैरपि स्वीकृतमस्ति इति ज्ञायते। कथं तथा ज्ञायते इति चेत् सोमक्रयणानन्तरं नाम प्रासन्वन्मेत्रावरुणाय दण्डप्रदानम् इत्यधिकरणे क्रीते सोमे मेत्रावरुणाय दण्डं प्रयच्छति इति तत्र वाक्यं प्रयुक्तं। तत्र मैत्रावरुणाय इत्यत्र या चतुर्थी वर्तते तद्विषये विचारः नाम सोमक्रयणानन्तरं मैत्रावरुणाय प्रोक्तं दण्डदानं प्रतिपत्तिकर्म अर्थकर्म वा इति संदिह्य चात्वाले कृष्णविषाणानां प्रास्यतीति वद्दण्डदानं प्रतिपत्तिकर्म दण्डेन दीक्षयतीति दीक्षायां दण्डस्य विनियुक्तत्वादिति पूर्वपक्षयित्वा मैत्रावरुणाय इति संप्रदाने चतुर्थी श्रवणात् संप्रदानस्य च क्रियोद्देश्यत्वात् उद्देश्यत्वस्य च प्राधान्य समनीयतत्वात् मैत्रावरुणस्य उद्देश्यत्वलक्षण प्राधान्यावगमात् दण्डदानम् अर्थकर्म प्रधानकर्मैव न तु प्रतिपत्तिकर्म इति सिद्धान्तितं मीमांसा दर्शने। उपर्युक्तस्य आकीर्ण
करस्य द्रव्यस्य विहित प्रदेशे प्रक्षेपः प्रतिपत्ति कर्म। यत्तु कर्म स्वातंत्र्येण मुख्य कर्मणः उपकारकं तत् प्रधान कर्म अर्थकर्म चे इत्युच्यते इति अर्थ प्रतिपत्ति कर्मणोः भेदः तत्र कृतः। अयं विचारः विस्तरेण तत्तद् व्याख्यानेषु उपलभ्यते। अत्र संगृह्य भवतां कृते उक्तः अपेक्षितः अंशः अस्माकम् इयानेव आसीत्, नाम उद्देश्यत्वं चतुर्थ्यर्थः कथं भवति इति तत्रापि निरूपितम्। अनेन व्याख्यानेन उद्देश्यः चतुर्थी विभक्तेः अर्थः इत्यत्र मीमांसा प्रमाणेन दृढीकृतः। अधुना संप्रदानस्य लक्षणान्तरं किञ्चित् कथ्यते। तत्र अकर्मक क्रियोद्देश्यत्वं संप्रदानत्वम् इति लक्षणान्तरमपि ग्रन्थे उक्तम्। यथा पत्येषेते इत्यत्र पत्युद्देश्यकं नायिकाकर्तृकं शयनम् इति बोधः जायते। पत्युः संप्रदानत्वं च अकर्मक शीङ् धातु क्रियोद्देश्यत्वात् तत्र। अत्र कश्चन प्रश्नः भवति, दानादीनां तदर्थत्वात् तादर्थ्ये चतुर्थ्या सिद्धौ किमनेन कर्मणायमभिप्रेति स संप्रदानम् इति बृहत्सूत्रेण संप्रदान संज्ञा विधानम् इति चेत् चतुर्थी संप्रदाने इति सूत्रं तु रुच्यर्थानां प्रीयमाणः इत्यादि सूत्र विहित संप्रदान संज्ञा विषये चतुर्थी संपादनाय इति चेत् अत्र एवं समाधानं तथा वक्तुं तु न शक्यते। दान क्रिया कर्मभूतस्य गवादेः ब्राह्मणार्थत्वेन तत्र तादर्थ्ये चतुर्थी तु भवत्येव। तथापि दान क्रियायाः परलोकाद्यर्थत्वात् ब्राह्मणार्थत्वाभावेन न हि तस्य चतुर्थ्यन्तार्थस्य क्रियायाम् अन्वयः इति न तस्य कारकत्वम् इत्येतदर्थं कर्मणायमभिप्रेति स संप्रदानम् इति सूत्रेण तत्र कारकत्व संपादनाय संप्रदान संज्ञा तेन सूत्रेण वक्तव्या। तादर्थ्य चतुर्थ्यर्थस्तु उपकार्योपकारक भाव संबंधः। संप्रदानस्य तु उद्देश्यः इति उभयोः भेदः। अत्र उद्देश्यः इति अर्थः, तत्र उपकार्योपकारकत्व संबंधः इति। यथा ब्राह्मणाय दधि इत्यत्र ब्राह्मणोपकारकम् इति बोधः जायते। इत्येतावता संप्रदान विषयः समाप्तः। अधुना अपादान विषयस्य उपक्रमः क्रियते। तत्र अपादानत्वं नाम किम् इत्युक्ते तत्र इति जिज्ञासायां तत्र ग्रन्थकारः कथयति, तत्तत् कर्तृसमवेत तत्तत् क्रियाजन्य प्रकृतधात्ववाच्य विभागाश्रयत्वम् अपादानत्वम् तदेव अवधित्वं च। अत्र बोधप्रकारस्तु इत्थं, तत्तत् कर्तृसमवेताया तत्तत् क्रिया तज्जन्यः प्रकृतधात्ववाच्यः यः विभागः तदाश्रयत्वम् अपादानत्वम् इति। एकत्र समन्वयं पश्यामः। देवदत्तः ग्रामादायाति इत्यत्र समन्वयः क्रियते। अत्र उदाहरणे प्रकृते कर्ता भवति देवदत्तः। तस्मिन् देवदत्ते कर्तरी समवेता नाम समवायेन स्थिता या क्रिया उत्तरदेश संयोगानुकूला पादप्रक्षेपादिरूपा आगमन क्रिया, तज्जन्यः प्रकृतधात्ववाच्यः यः विभागः तदाश्रयत्वं ग्रामस्य अस्ति इति लक्षण समन्वयः अत्र भवति। अयञ्च विभागः न केवलः वास्तविकः अपितु बुद्धिकृतोऽपि। तेन माथुराः पाटलिपुत्रकेभ्यः आढ्यतरा इत्यादौ बुद्धिपरिकल्पित अपादानत्वमाश्रित्य भाष्ये पंचमी साधिता। अतएव चैत्रो मैत्रात् सुंदरः इत्यादि लोके प्रयोगश्च संगच्छते। अन्यथा तु बुद्धिपरिकल्पितम् अपादानत्वं न भवति इति यदि कथयामः तर्हि चैत्रो मैत्रात् सुंदरः इत्यत्र कथं वा तत्र अवधित्वं निर्णेयम् इत्यादिकम्। अत्र अस्माभिः लक्षणमुक्तं, तत्र दलसार्थक्यं प्रत्येकं पश्यामः। वृक्षं त्यजति खगः इति प्रयोगः। इति प्रयोगे वृक्षस्य अपादानत्ववारणाय प्रकृतधात्ववाच्य इति पदं तत्र निवेशितं लक्षणे। प्रकृतधातुवाच्यत्वादि विभागस्य प्रकृते वृक्षस्य कर्मत्वं सिद्ध्यति। अत्र विभागः त्यजधातुवाच्यः न तु अवाच्यः, तेन तदाश्रयस्य कर्मसंज्ञैव भवति। वृक्षं त्यजति खगः इति रूपं सिद्ध्यति। वृक्षम् इत्यत्र
अपादानत्व आपत्तिः नास्ति इति। एवमेव परस्परस्मात् मेषाव अपसरतः इत्यत्र परस्परस्मात् इत्यस्य अपादानत्व साधनाय तत्तत् कर्तृ इति विशेषणं दत्तम्। तत्तत् कर्तृ समवेत तत्तत् क्रियाजन्य इत्यादि रीत्या लक्षणमुक्तं तत्तत् कर्तृ इति विशेषणम् अपादानत्व साधनाय परस्परस्माद् इत्यस्य दत्तमस्ति। तदेवं तत्तत् पशुविशेषनिष्ठ व्यापारजन्य विभागाश्रयः तत्तत् पशुविशेषः। किंच मेषपदवाच्ययोः पशुविशेषयोः क्रियाश्रयत्व विवक्षा परस्पर पदवाच्ययोः तयोस्तु विभागाश्रयत्व विवक्षा। एकत्र क्रियाश्रयत्व विवक्षा अपरत्र विभागाश्रयत्व विवक्षा इति औपाधिकः तयोः भेदः कल्पितः। शब्दरूप उपाधिकृत भेदोपि अर्थे गृह्यते इति न्यायात् तत्र उदाहरणं प्रसिद्धमेव। यथा आत्मना आत्मानं वेत्ति इत्यत्र शरीरावच्छिन्नं कर्तृ अंतःकरणावच्छिन्नं करणं निरवच्छिन्नं निरीहं कर्म इति कृत्वा एकस्यैव शब्दभेदात् भेदः शब्दाल् लिङ्गितस्यैव सर्वत्र भानात्। तस्मात् आत्मना आत्मानं वेत्ति इत्यादि प्रयोगाः संगच्छन्ते। तदुक्तं नसोस्ति प्रत्ययो लोके यशब्दानुगमादृते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। नाम एकस्यैव शब्दभेदात् भेदः शब्दाल् लिङ्गितस्यैव इति भानं कथं भवति इत्यत्र इयं हरिकारिका प्रमाणत्वेन उपन्यस्ता। नसोस्ति प्रत्ययो लोके नाम तादृशः प्रत्यय नाम ज्ञानं लोके नास्ति यः प्रत्ययः शब्दानुगमादृते तत्र शब्दं विना भवितुमर्हति इति। अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते। तत्र अनुविद्धमिव ज्ञानं तावत् सर्वमपि ज्ञानं सर्वविधं ज्ञानं शब्देनैव भासते इति तस्य अर्थः। अत्र कश्चन प्रश्नः उदेति। यद्येवम् औपाधिकभेदमादाय अपादानत्वे सिद्धे नाम अपादानत्वम् अनया रीत्यापि सिद्ध्यति औपाधिकभेदमादाय तर्हि तत्तत् कर्तृसमवेत इत्यस्य किं प्रयोजनम् इत्युक्ते पर्वतात् पततः अश्वात् पतति अश्ववाहः इत्यत्र अश्वस्य अपादानत्वाय तदपेक्षितम्। यतः अत्र पतनक्रियाद्वयमस्ति कर्तृद्वय समवेतं च तत्। अतः तत्तत् कर्तृनिष्ठ क्रियाजन्य प्रकृतधात्ववाच्य विभागाश्रयत्वस्य अश्वस्य अपादानत्व सिद्धिः अत्र जायते। अत्र पुनः शंका। एवमपि वृक्षात् पर्णं पतति इत्यादौ तादृशफलाश्रयत्वात् पर्णस्य अपादानत्वं कुतो न स्यात् विभागस्यापि दुष्टत्वात्। यथा संयोगः दुष्टः तथा विभागोऽपि दुष्टः अयमस्मात् विभक्तः इत्यादि रीत्या प्रतीत्या। एवञ्च अत्र समाधानमुच्यते पर्णस्य तु परया कर्तृसंज्ञया बाधात् कर्तृत्वमेव भवति। अतएव अपादानमुत्तराणि कारकाणि बाधन्ते इति भाष्यमपि तत्र संगच्छते। इत्येतावता ग्रंथकारेण स्वमतरीत्या अपादानत्वं परिष्कृतं। तत्र दलसार्थक्यं समन्वयश्च सर्वमपि प्रदर्शितम्। अधुना भूषणकारमतानुवादः तत्खण्डनञ्च प्रस्तूयते। तत्र भूषणकारः गत्यनाविष्टे सति तज्जन्यविभागाश्रयत्वम् अपादानत्वम् इति कथयति। तत्र भूषणकारस्य अयमाशयः यत् परस्परस्मात् मेषावपसरतः इत्यत्र एकः मेषः निश्चलः इत्यर्थः। तस्माद् मेषाद् अपसरन् नाम विभागजनक क्रियाश्रयो यो मेषः तत्क्रियामादाय निश्चलमेषस्य ध्रुवत्वम्। एवञ्च तत्तन्मेषवृत्तिक्रियायाः व्यक्तेः तद्व्यक्तिभिन्नत्वेन भिन्नयोः उभयोः तत्क्रिया अनाश्रयत्वात् अपादानत्वम्। अनया रीत्या परस्परस्मात् मेषावपसरतः इत्यत्र भूषणकारेण अपादानत्वं साधितम् एकस्य मेषस्य। परन्तु ग्रन्थकारस्तु तत्र प्रत्यवतिष्ठते तदनुसारेण उभयोरपि मेषयोः अपसरण क्रियाश्रयत्वात् कुड्यात् पततः अश्वात् पतति इति वाक्ये च अश्वस्य च
पतन क्रियाश्रयत्वात् अपादानत्वं न स्यात्। यतो हि अपसरतः इत्युक्ते सा क्रिया उभयनिष्ठा भवति, उभौ अपि तदानीम् अपसरतः खलु। तस्मात् तदारहाय एवमेव कुड्यात् पततः अथवा पर्वतात् पततः अश्वात् पतति इत्युक्ते चलन्नेव पतति, सा धावन् पतति, अतएव धावतः अश्वात् पतति इत्यादि प्रयोगः। तस्मात् अश्वस्य तत्र पतन क्रियाश्रयत्वात् अपादानत्वं न स्यात्, एवमेव मेषस्यापि इत्युक्ते तत्र पुनः प्रतिबन्ध्य मध्ये आक्षेपः न च अत्र श्रधातूना गतिद्वयस्य उपादानात् एकनिष्ठां गतिं प्रति इतरस्य अपादानत्वम् अविरुद्धम् इति तु न वक्तव्यम्। कुतः इत्युक्ते क्रियायाः एकत्वात्। एकः मेषः अपसरति, अपरः अपसरति, तस्मात् एतन्निष्ठा क्रिया भिन्ना तन्निष्ठा क्रिया भिन्ना इति विभागः तत्र नास्ति, क्रियायाः एकत्वात्। किमत्र प्रमाणम् इत्युक्ते अतएव न वै तिङन्तान्येकशेषारम्भं प्रयोजयन्ति क्रियायाः एकत्वात् इति भाष्यमपि तत्र संगच्छते क्रियायाः एकत्वे। एवञ्च एतावता निरूपितः पञ्चम्यर्थः भवति अवधि। एतावता अस्माभिः अपादानत्वं परिष्कृतं, तत्र पञ्चम्यर्थः सः तस्य पञ्चम्यर्थः कः इत्युक्ते अवधि इति। वृक्षावधिकं पर्णकर्तृकं पतनम् इति बोधः। तत्र वृक्षात् पर्णं पतति इत्यत्र वृक्षावधिकं पर्णकर्तृकं पतनम् इति बोधः जायते। एवमेव पर्वतात् पततः अश्वात् पतति इत्यत्र पर्वतावधिक पतनाश्रयाभिन्न अश्वावधिकम् अश्ववाहकर्तृकं पतनम् इति बोधः। एवमेव परस्परस्मात् मेषावपसरतः इत्यत्र परस्परमेषावधिकं द्वित्वावच्छिन्नं मेषकर्तृकम् अपसरणम् इति बोधः। अनेन पञ्चम्यर्थोऽपि समाप्तः। अधुना सप्तम्यर्थः विचार्यते। तत्र अधिकरणस्वरूपं किं, पुनः तस्य त्रैविध्यं च वर्तते, तदपि निरूपयिष्यते। तस्मात् अधिकरणस्वरूपं तस्य त्रैविध्यं च आदौ विचार्यते। कर्तृकर्म द्वारक फल व्यापार आधारत्वम् अधिकरणत्वम् इति लक्षणम्। अतएव कौमुद्यामपि आधारोधिकरणम् इत्यस्य सूत्रस्य कर्तृकर्म द्वारा क्रियायाः आधारस्य अधिकरण संज्ञा भवति इत्यर्थः वर्ण्यते। यथा स्थाल्यामोदनं गृहे पचति इत्यादौ कर्मद्वारक विक्लृतिरूप फलाधारः स्थाली, कर्तृद्वारक व्यापाराधारः गृहमिति। अत्र अयं विशेषः उच्यते ग्रन्थकारेण। कर्तृकर्मादि संज्ञाभिः अधिकरण संज्ञायाः बाधे सति क्रियाश्रयस्य कर्तुः फलाश्रयस्य कर्मणश्च यदि अधिकरण संज्ञा न स्यात् तर्हि अधिकरण संज्ञायाः कुत्र वा प्रवृत्तिः इति प्रश्ने एवं तत्र समाधत्ते। आधारोधिकरणमिति सूत्रे कारके इति पदमधिक्रियते। तच्च पदं क्रियाजनक परं करोति, क्रियां जनयति, निर्वर्तयति, व्युत्पादयति इत्यादि रीत्या तत्र कारकपदं क्रियाजनक परम्। एवञ्च क्रियायाः जनकम् आधारोधिकरण संज्ञं स्यात् इति सूत्रार्थः पर्यवस्यति। तत्र कस्य आधारः अधिकरण संज्ञः स्यात् इति आशंकायाम् उपस्थितत्वात् क्रियायाः आधार एव, क्रियायाः आधार एव अधिकरण संज्ञकः स्यात् इति फलति। तथा च क्रियायाः एव आधार अधिकरणम् इति सूत्राल्लब्धं। तेन साक्षात् क्रियाश्रयत्वाभावेपि कर्तृकर्म द्वारा परंपरया क्रियाश्रयत्वात् अधिकरण संज्ञां कृत्वा सप्तमी तत्र उपपादनीया। ननु सूत्रेण तावत् साक्षात् क्रियाश्रयस्यैव अधिकरण संज्ञा विधीयते, परंपरया क्रियाश्रयस्य अधिकरण संज्ञायां किं प्रमाणम् इति चेत् आधारोधिकरणम् इति सूत्रमेव तत्र प्रमाणं भवति। तथा हि तेन सूत्रेण क्रियाश्रयस्य अधिकरण संज्ञा विधीयते। क्रियाश्रयस्य च परत्वात् कर्तृसंज्ञा भवति, फलाश्रयस्य च कर्मसंज्ञा भवति। तथा सति अधिकरण संज्ञा तु कुत्रापि न प्रवर्तते, सा अनवकाशा। एवञ्च अनवकाशा भूत्वा परंपरया क्रियाश्रये प्रवर्तते। अर्थात कर्तृकर्म द्वारा क्रियाश्रये अधिकरण संज्ञा प्रवर्तते। एवञ्च कर्तृद्वारा क्रियाश्रयस्य गृहस्य अधिकरण संज्ञा कर्म द्वारा क्रियाश्रयस्य स्थाल्याः अधिकरण संज्ञा सिद्ध्यति इति स्थाल्यां पचति गेहे इत्यादि प्रयोगेषु अधिकरणत्व उपपत्तिः।
अत्रार्थे वाक्यपदीयेपि एवम् उक्तमस्ति। तत्र वाक्यपदीयकारस्य सम्मतिं प्रदर्शयति ग्रन्थकारः। कर्तृकर्म व्यवहिताम् असाक्षात् धारयत् क्रियाम् उपपूर्वत् क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतम् इति। कर्तृकर्म व्यवहिताम् असाक्षात् धारयत् क्रियाम् उपपूर्वत् क्रियासिद्धौ शास्त्रेऽधिकरणं स्मृतमिति तत्र वाक्यपदीयकारोपि एवमेव कथयति। नाम कर्तृकर्म द्वारा तत्र तद्द्वारक संबंधेन परंपरया वा क्रियायाः यः आधारः तस्य अधिकरण संज्ञा वक्तव्या इति। अधुना अधिकरणस्य त्रैविध्यं निरूप्यते। एतच्च अधिकरणम् औपश्लेषिकं वैषयिकम् अभिव्यापकं च इति भेदेन त्रिधा। तत्र औपश्लेषिकं नाम उपश्लेषो नाम संयोगादि संबंधः। तत्कृतम् अधिकरणम् औपश्लेषिकम् इत्यर्थः। विषयता संबंध कृतम् अधिकरणं वैषयिकम् अधिकरणं सकल अवयव व्याप्तीकृत अधिकरणम् अभिव्यापकाधिकरणम् इति उच्यते। तत्र उदाहरणानि यथा कटेशेते इत्यत्र कर्तृगतां शयनक्रियां प्रति कटस्य संयोग संबंधं पुरस्कृत्य देवदत्तद्वारा तदाधारत्वात् अधिकरणत्वम्। इदं कर्तृद्वारक उपश्लेषिक अधिकरणम् इत्युच्यते। स्थाल्यां पचति इत्यत्र तु कर्मगतां पाकक्रियां प्रति स्थाल्याः संयोग संबंधं पुरस्कृत्य तण्डुलद्वारा अधिकरणत्वम्। इदञ्च कर्मद्वारक औपश्लेषिकम् अधिकरणम् इत्युच्यते। वैषयिकस्य अधिकरणस्य उदाहरणं भवति मोक्षे इच्छा अस्ति। तत्र अधिकरणस्य मोक्षस्य आधेयस्य इच्छायाश्च विषयता संबंधः। इच्छायां विषयः मोक्षः, तस्माद् इच्छा विषयता संबंधेन मोक्षे वर्तते इति प्रक्रियानुरोधेन विषयता संबंधकृतम् अधिकरणं हि मोक्षः। कर्तृभूत इच्छागतां सत्ता क्रियां प्रति मोक्षस्य विषयता संबंध पुरस्कारेण इच्छाधारत्वात् अधिकरणत्वम् इति सारः। तस्मात् तद्वाचकात् सप्तमी उपपद्यते। अभिव्यापक अधिकरणस्य उदाहरणं भवति तिलेषु तैलमिति। तत्र हि तैलं कृत्स्न अवयवान् व्याप्य तिलेषु तिष्ठति। तैलगत सत्ता क्रियां प्रति तिलस्य व्याप्ति संबंधं पुरस्कृत्य अधिकरणत्वात् भवति अभिव्यापकाधिकरणस्य उदाहरणमिदम्। इत्येतावता अधिकरणत्वं नाम किं, तस्य त्रैविध्यम् एतत् सर्वम् उपपाद्य भावसप्तम्याः विचारः क्रियते। तत्र ज्ञापक क्रियाश्रयवाचकाद् उत्पन्नायाः सति सप्तम्यास्तु क्रियांतर ज्ञापकत्वम् अर्थः। तत्र अनिर्णीत कालिकायाः क्रियायाः निर्णीत कालिका ज्ञापिका। यथा गोषु दुह्यमानासु गतः इत्यादौ गोनिष्ठ दोहन क्रिया ज्ञापित गमनाश्रयश्चेत्रः इति बोधः तत्र जायते। एतावता अधिकरणस्य विचारोपि संपन्नः अधिकरणकारकस्य। सम्प्रति षष्ठी विचारः प्रस्तूयते। षष्ठ्यास्तु न कारकत्वम्। तदधिकृत्य अधुना कथयति कारक प्रातिपदिकार्थ व्यतिरिक्तः स्वस्वामी भावादि संबंधः षष्ठ्या वाच्यः। तत्र राज्ञः पुरुषः इत्यादौ षष्ठी वाच्य संबंधस्य आश्रयाश्रयी भाव संबंधेन पुरुषे अन्वयः राजनिरूपित संबंधवान पुरुषः इति बोधात् तथा। तस्मात् कारक प्रातिपदिकार्थ व्यतिरिक्तः यः संबंधः वर्तते स्वस्वामी भावादि संबंधः सः षष्ठ्या उच्यते इति तत्र षष्ठी विधीयते। अस्तु, तत्र काचित् शंका भवति, ननु संबंधस्य उभयनिष्ठत्वात् पुरुष शब्दात् अपि षष्ठी उपपत्तिः अस्तु इति चेत् कोऽभिप्रायः प्रश्नस्य इत्युक्ते संबंधो हि द्विष्टः भवति। तर्हि संबंधः द्विष्टः भवति चेत् यथा राज्ञः पुरुषः इत्यत्र राजनिरूपित संबंधवान् पुरुषः वर्तते तद्वत् तादृशेव संबंधः राजनी अपि वर्तते संबंधस्य दुष्टत्वात्। तर्हि एकत्र षष्ठी अस्माभिः क्रियते राजपदोत्तर, पुरुष शब्दात् कुतो न भवति, तत्रापि षष्ठी उपपत्तिः अस्तु, संबंधः तत्रापि वर्तते इति चेत् अत्र समाधानमेव उच्यते। राजसंबंधी पुरुष इति विवक्षायां राजशब्दात् एव षष्ठी भवति। प्रकृत्यर्थ प्रत्ययार्थयोः प्रत्ययार्थस्यैव प्राधान्यम् इति व्युत्पत्त्यनुरोधात्। अन्यथा
तद्विवक्षायां राजा पुरुषस्य इति पुरुषशब्दात् षष्ठ्या पुरुषार्थं प्रति षष्ठ्यर्थस्य विशेषणत्वापत्या व्युत्पत्तिभंगापत्तेः नाम व्युत्पत्तिविरोधः स्यात् इति कारणात् अत्र राज शब्दात् एव षष्ठी भवति न तु पुरुषशब्दात् इति। अतएव तत्र वाक्यपदीयेपि उक्तं भेद्यभेदकयोश्चैकः सम्बन्धोऽन्योन्यमिष्यते द्विष्ठो यद्यपि सम्बन्धः षष्ठ्युत्पत्तिस्तु भेदकात्। तत्र भेदकात् षष्ठ्युत्पत्तिः भवति। भेद्यभेदकयोः एकः सम्बन्धः अन्योन्यमिष्यते उभयत्र वर्तते। द्विष्ठश्च यद्यपि तथापि सः सम्बन्धः दुष्टः अस्ति चेदपि षष्ठ्युत्पत्तिस्तु भेदकादेव भवति। भेदको नाम सम्बन्धनिरूपकः यः वर्तते। तस्मात् भेद्यस्तु निरूपित सम्बन्धाश्रयः, अत एव राजनिरूपित सम्बन्धाश्रयः पुरुषः इति उक्तमासीत्। इति एतावता षट्कारकाणि निरूपितानि। तेन अयं नाम कारकनिरूपणाख्यः पाठः सम्पन्नः। तृतीयः पाठः अयमासीत् कारके। सर्वेषामपि कारकाणां विचारः अत्र सम्पन्नः। अधुना अधीतानां विषयाणां सिंहावलोकनन्यायेन पुनः बोधः कार्यते साररूपेण। तत्र आदौ सम्प्रदाननिरूपणं कृतम् अत्र अस्मिन् पाठे। तल्लक्षणं तु क्रियामात्रकर्मसम्बन्धाय क्रियायामुद्देश्यं यत्कारकं तत्त्वं सम्प्रदानत्वं। यथा ब्राह्मणाय गां ददाति इत्यत्र दानक्रिया कर्मीभूत गोसम्बन्धाय ब्राह्मणः दानक्रिया उद्देश्यः, गोब्राह्मणयोः स्वस्वामी भाव संबंधः। धात्वर्थ भूत कर्म संबंधार्थम क्रियायाम उद्देश्य भूतम अर्थात यदुद्देश्य कर्म क्रियते तत्कारकं संप्रदानं भवति इति निर्णयः। उद्देश्य कर्मणोः परस्परं स्वस्वामी भाव ज्ञेय ज्ञातृभावादि संबंधः। ज्ञेय ज्ञातृभाव संबंधोदाहरणं तु चैत्रो मैत्राय कथां श्रावयति इति। अत्र दाधात्वर्थस्तु स्वस्वत्व निवृत्तिपूर्वक परस्वत्वोत्पत्तिरिति मत्वा संप्रदानं नाम अन्वर्थ संज्ञा इति स्वीकृत्य वृत्तिकारः रजकस्य वस्त्रं ददाति एव तत्र न तु चतुर्थी तत्र परस्वत्वस्य अनुत्पत्तेः इति कथयति। भाष्यकारास्तु नेयमन्वर्थ संज्ञा अतः रजकाय वस्त्रं ददाति इति चतुर्थी उपपद्यते एव। तत्र च प्रमाणं भाष्यकार प्रयोग एव तत्र वर्तते। तद्धि खंडिकोपाध्यायः शिष्याय चपेटां ददाति। नह्यत्र कथमपि स्वस्वत्व निवृत्तिः परस्वत्व उत्पत्तिश्च शक्या वक्तुं। ततः चतुर्थ्यर्थः उद्देश्यः तच्च मीमांसा शास्त्रेऽपि प्रासन्वन्मेत्रावरुणाय दण्डं प्रयच्छति इति। न दण्डं न प्रतिपत्तिकर्म अपितु नाम दण्डदानं न प्रतिपत्तिकर्म अपितु प्रधानकर्म एव। ततः तत्र दाधात्वर्थः उपलक्षणम् एवं संप्रदानस्य लक्षणान्तरम् उक्त्वा अन्ये च विचाराः ये संप्रदान विषये प्रवृत्ताः ते सम्यक् अधिगताः भवद्भिः। अग्रे च अपादान निरूपणे अपादान लक्षणम् उक्तं। तद्धि तत्तत् कर्तृसमवेत तत्तत् क्रियाजन्य प्रकृत धात्व वाच्य विभागाश्रयत्वम् अपादानत्वम्। ततः भूषणकार मतानुवादः तत्खण्डनम् एवमेव अधिकरण विचारः। तत्र कथं परंपरा संबंधेन कर्तृकर्म द्वारा क्रियायाः आधारस्य अधिकरण संज्ञा भवति इति निरूपितम्। अधिकरण त्रैविध्यं निरूप्य भावसप्तम्याः कः अर्थः इति प्रतिपाद्य षष्ठी विचार प्रसंगे राज्ञः पुरुषः इत्यादौ पुरुष शब्दात् षष्ठी तु प्रकृति प्रत्ययार्थयोः प्रत्ययार्थस्य प्राधान्यम् इति व्युत्पत्ति विरोधात् न भवति इति। एतावता षष्ठी न भवति इति विचारेण अयं पाठः समाप्तः। समाप्तं च कारकनिरूपणम्। शुभमस्तु।